तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादिगवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवश्च प्रजापतिः महेन्द्रो जनरत्नारो यमः सोमो यमापतिः पितरवसुतान्य यस्मिनो मरुतो मनभो वायुर्वृष्टि प्रजा प्राणोऽधिकर्ता प्रभाकरः आदित्य सविता सूर्य खगः पोषाकवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः नारिग्रहसहस्राद्रि सप्तसप्तिर्मरीचिमा यमिरोन्मदनस्तं पुष्पस्ता माताण्डांशुमा हिरण्यगर्भशिशिरस्तपनो भास्करो रविः अग्निगर्भो दिदेवपुत्रः शङ्खशिशिरनाशनः व्योमनादस्तमोभेदी रुग्यजसामपारगः गणऋषिरगामित्रो विद्यवीदीशवङ्गमः आरवीमण्डली मृत्युः वेङ्कटः सर्वतापनः कविर्विश्वो महातेज रक्तसर्वभवोद्भवः नक्षत्रगणताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तुते नमः पूर्वाय गिरे पश्चिमे गिरे नमः ज्योतिर्गणानां पतये विनाधिपतये नमः जयाय देवत्राय हर्यश्वाय नमो नमः नमो नमः सहस्राक्षो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय माताण्डाय नमो नमः ब्रह्मेशानां सुरेशाय सूर्याय आदित्यवक्षसे वासते सर्वपक्षाय रौद्राय वक्षे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने प्रत्यग्नाय देवाय ज्योतिषाम्पतये नमः सप्तकामीकराभाय वह्नये विश्वकर्मणे नमः समोऽभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष रक्षत्येष वत्सिभिः एष शुद्धेषु जागर्ति भूतेषु परमेश्वरः एष शैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणं वेदश्चक्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि भोग्येषु सर्व एष रविप्रभुः येन मावत्सु कृत्येषु आन्धारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावपीरतिनाभव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिं एतत्त्रिविधं दत्त्वा युद्धेषु समेष्यति अस्मिन् महाबाहो रावणं त्वं वदिष्यसि एवमुक्तारदारस्यो जगामशेषागतम् एतच्छ्रुत्वा महातेजा नश्यशोको भवत्तदा धारयामास सुग्रीवो राघवं प्रेतात्मवान् आदित्यं प्रेषयित्वा तु परं हर्षमवाप्तवान् विराजम्य सुचिर्भूता गणराधाय वीर्यवान् रावणं प्रेषयिष्टात्मा युद्धाय समुपागमत् सर्वयज्ञेन मन्त्रावले लक्ष्यधृतो भवत् अधरविरवलनिरीक्षणामं बुद्धमदहनः परमं प्रपुष्यमानः संशयं विदित्वा सुरगणगतो